अयि संस्कृत सुधा रसास्वादन समुत्सुकाः वार्तावली द्रष्टारः अभिनन्दामः सर्वान् कार्यक्रमस्यास्य नूतनेऽस्मिन् अङ्के। अहमस्मि गवीश द्विवेदी। अहं च अस्मि रेखा। जानीयुरेव दर्शकाः यत् नातिचिरमेव इयं वार्तावली शताङ्कं प्रयास्यति। किमर्थं केवलं शताङ्कम्? अहं तु कामये यदेष संस्कृतभाषा समलङ्कृतः साप्ताहिकः कार्यक्रमः सहस्रतमाङ्कम् अथवा ततोप्यधिकाङ्कं यावत् गच्छेत्। तत्तु अहमपि कामये, परं तृष्णया अलम्। सन्तोषस्तावत् करणीयः, यतो हि सन्तोषः परमं सुखमिति कथ्यते। अद्यतनं सुभाषितमपि सन्तोषं महिमानमेव उपस्थापयति। अन्तो नास्ति पिपासायाः सन्तोषः परमं सुखम्। तस्मात् सन्तोषमेवेह परं पश्यन्ति पंडिताः। तृष्णा का कहीं अंत नहीं है, संतोष ही परम सुख है। अतः विद्वान पुरुष इस संसार में संतोष को ही सर्वश्रेष्ठ मानते हैं। There is no end to lust for worldly pleasures. Mind is ever attached to them. However, true pleasure lies in contentment. Hence, wise men always extol contentment as the highest virtue. सत्यमेव उक्तं गवीश, परम इदमपि तथ्यमस्ति यत् सन्तोषकारणग्रस्ताः हि संघटन्ते लोके विविध घटनाः। तत्रापि कारणं सन्तुष्टचेताः असन्तुष्टमनाश्च मानवः। तर्हि जानीमः केन्द्रज प्रभागान्तर्गतं सप्ताहेऽस्मिन् घटिताः वार्ताः सप्रवाहम्। महात्मा गांधी विहितस्य चम्पारणान्दोलनस्य शताब्दपूर्त्यवसरे प्रधानमन्त्री नरेन्द्र मोदी डिजिटल इत्याङ्किकी प्रदर्शनीं समुद्घाटयत्। प्रधानमन्त्री प्रत्यपादयत् यत् चम्पारण सत्याग्रहद्वारा पञ्चामृतलब्धेः परं राष्ट्रं सम्प्रति सत्याग्रहतः स्वच्छाग्रहं प्रति अग्रेसरम्। अष्टराज्यानां 10 विधानसभासनेभ्यः सम्पन्नोपनिर्वाचने भाजपादलस्य प्राबल्यं पुनरपि दृष्टिपथम् आयातम्। असम, दिल्ली, मध्यप्रदेश, झारखण्ड, कर्णाटक, राजस्थान, हिमाचल प्रदेश इत्येतेषु राज्येषु सम्पन्नोपनिर्वाचनेषु भाजपादलेन 10 आसनानि विजितानि। तत्रैव कांग्रेसदलेन आसनत्रयम् अधिगतम्। बाबा साहब भीमराव अम्बेडकरस्य जयन्त्यवसरे प्रधानमन्त्री नरेन्द्र मोदी नागपुरस्य दीक्षाभूमौ प्रार्थनासभायां सम्मिलितः। अत्र च प्रधानमन्त्रिणा आङ्किकीय वित्तव्यवहारं वर्धयितुं भीमाधारमञ्चः समारब्धः। शतदिवसीय डिजिधन मेलकस्यावसानावसरे लकी ग्राहक इत्यस्याः भाग्यशाली ग्राहकयोजनायाः डिजिधन व्यापारयोजनायाश्च यदृच्छया चिताः विजेतारोऽपि तेन सम्मानिताः। भाजपा दलस्य वरिष्ठ नेता मुरली मनोहर जोशी बाबा साहब भीमराव अम्बेडकरं तस्य जयन्त्यवसरे सश्रद्धं संस्मृत्य राष्ट्रभाषा स्यात् संस्कृतम् इति तदीय प्रबलपक्षं प्रख्यापितवान्। बाबा साहब अम्बेडकर देश में एक सूत्रता लाने के लिए और भाषाई झगड़ों से देश को मुक्त रखने के लिए संस्कृत को राष्ट्रभाषा बनाने के पक्ष में थे। और उनका तर्क ये था कि एक भाषा जो सबके लिए तटस्थ है, किसी राज्य की भाषा नहीं है, प्रांत की भाषा नहीं है और सबकी भाषा भी है। पाकिस्ताने गुप्तचराचरणस्यारोपिणे भारतीय नागरिकाय कुलभूषण जाधवाय मृत्युदण्डः श्रावितः। भारतेन पाकिस्तानीयम् उच्चायुक्तम् आकार्य आपत्तिप्रकटनपुरस्सरं च प्रोक्तं यत् विधिव्यवस्थायाः मूलभूतसिद्धान्तानाम् अनुपालनं विनैव मृत्युदण्डप्रदानं भारतेन सुनियोजितहत्या इत्येव प्रख्यापयिष्यते। राष्ट्रपति प्रणब मुखर्जी राष्ट्रपति भवने समायोजिते समारोहे विशिष्ट योगदानाय विशिष्ट जनत्रयाय पद्मविभूषणं, 4 संख्याकेभ्यः पद्मभूषणं, अन्येभ्यः 37 जनेभ्यः पद्मश्री पुरस्कारं प्रायच्छत्। अवधेयास्पदमिदं यत् अस्मिन् क्रमे 89 पद्मपुरस्काराः घोषिताः आसन्। संसदः अर्थसंकल्पना सत्रावसानेन सहैव राज्यसभायाः लोकसभायाश्च कार्यजातम् अनिश्चितकालावधये स्थगितं वर्तते। ऐषमः अर्थसंकल्पना सत्रे लोकसभाया 23, राज्यसभया च 14 विधेयकानि समभ्युपगतानि। प्रधानमन्त्रिणा नरेन्द्र मोदिना सत्रमिदं बहु साफल्यकरं प्रतिपादितम्। केन्द्रीय गृहमंत्री राजनाथ सिंह भारत के वीर इत्याख्यं वेब पोर्टल इत्यस्य अन्तर्जालीय प्रवेशद्वारस्य दूरभाषीय तन्त्रं प्रवर्तितवान्। एतन्माध्यमेन हुतिङ्गतानां वीरभटानां परिजनेभ्यः अध्यन्तर्जालमाध्यमेन आर्थिक साहाय्योपपादनं सम्भवेत्।
संयुक्तराज्यामेरिकया ISIS इत्यातङ्किगुल्मविरुद्धम् आक्रमणानुगुणं स्वीयपदक्षेपं तीव्रीकुर्वता अफगानिस्तानस्य नानगरहर मध्ये बृहत्तमः परमाण्वस्त्रभिन्नः विस्फोटकः निपातितः। विस्फोटकोऽयं GBU 340 इति प्रोच्यते। विस्फोटकोऽयं मदर ऑफ ऑल बॉम्ब्स अर्थात् विस्फोटकसामग्रीणां जननी इत्युच्यते। विस्फोटकस्यास्य भारः प्रायः 1000 किलोग्राम मितः प्रतिपाद्यते। आशुतोष प्रभवान्विता विश्ववन्द्या च जाने भारत भूमिं वदन्ति विद्वांसोऽपि यत् भारतीय ज्ञान परंपरा अत्रत्या मनीषा च दुःख निवृत्तेः आत्मशान्तेश्च मार्गं प्रदर्शयतः। तस्मादेव न केवलं भारतीयाः अपितु वैदेशिकाः अपि भारतीये ज्ञानराशौ अवगाहमानाः दरीदृश्यन्ते। एतादृशेष्वेव जनेषु अन्यतमा ब्रिटेन देशीया लूसी गेस्ट महोदया वर्तते तृतीया प्रभागे अद्य अस्मदीया तिथिः। एतया सह संवादं साधितवती अस्मत्सहयोगिनी सिद्धिदात्री भारद्वाजः। वार्तावल्याः प्रियदर्शकाः, अद्य ज्ञास्यन्ति भवन्तः यत् कथं काचित् वैदेशिकी महिला ऑक्सफोर्ड विश्वविद्यालये विज्ञानविषयम् अधीत्य संस्कृतं ज्ञातुं भारतं तत्रापि काशीम् आगच्छति। तत्र संस्कृतमाहात्म्यं चिनुते, पुनः तेनाभिभूता सम्पूर्णं स्वीयं जीवनं सा समर्पयति संस्कृतसंवर्धनाय, संस्कृतिसंरक्षणाय। आम्, इयमस्ति इंग्लैंड देशीया लूसी गेस्ट महोदया अद्य काशी हिंदू विश्वविद्यालये विश्वनाथ मंदिरे साक्षात्कारार्थम् उपस्थिता। अयि संस्कृति प्रिये, स्वागतमत्र भवत्याः वार्तावल्याम्। धन्यवादः, भवत्याः कृपा वर्तते। सर्वप्रथमं ज्ञातुमिहे यत् भवती किम् उद्दिश्य कस्मिन् काले कदा भारतवर्षं समुपागतवती? पूर्व मम जीवने मया दृष्टं यत् हस्तयोः दानात् इत्यादेः पूर्णं भूयते, परन्तु अन्तः रिक्तो भूयते। अतः मम मनसि जिज्ञासा समुदिताः, अहं कास्मि। तस्मात् मम अध्ययनम् आरभ्य मम प्रश्न उत्तरं सम्प्राप्य अत्रैव आगतवती। अत्रैव आगत्य अहं जानामि यत् भारतीयसंस्कृतिमार्गः मम मार्गः एव वर्तते। एवं तर्हि भवत्याः जिज्ञासा आसीत् कास्मि इति। जिज्ञासायाः अस्याः समाधानं लब्धं न वा? एवम् अवश्यं लब्धम्। अवश्यम्, एवं शोभनम्। महोदय, संस्कृतभाषायाः विद्यायाश्च संरक्षणाय भवत्या शिवसङ्कल्पः कृतः। तत्र केषां सान्निध्यं साहाय्यं च भवत्या लब्धम्? मम गुरु ब्रह्म ऋषि विश्वात्म बावराजी महाराज वर्तते। साक्षात् भगवद्गीतायाः देवनागरी लिपिं दृष्ट्वा शान्ति ज्ञानं च प्राप्यते। मम गुरोः इच्छा वर्तते यत् अत्रैव अहं शास्त्रस्य अध्ययनं कर्तव्यम्। शास्त्रस्य अध्ययनेन सह स्वरूपाध्ययनम् अपि ज्ञातव्यम्। अतः अत्रैव आगत्य संस्कृतस्य अध्ययनं करिष्यामि, शास्त्रस्य अध्ययनं करिष्यामि, स्वरूपाध्ययनं करिष्यामि। मम गुरुजनः अत्रैव मम साहाय्यं कुर्वन्ति। प्रोफेसर् रामचन्द्र द्विवेदी महोदय, प्रोफेसर् कमलेशध्याः महोदयः, एवं प्रोफेसर् हरिप्रसाद अधिकारी महोदय। एवं महोदय, ज्ञातुमिच्छामि यत् संस्कृतप्रचारार्थं कतिविधाः प्रयासाः केन विधिना अनुष्ठीयन्ते भवत्या? तत्र किञ्चित् काठिन्यमपि अनुभूयते किम्? यदि अनुभूयते चेत् तर्हि कथम् अपसार्यते?
कथनीयं कथं भवेत्? एवं काठिन्यमेव नास्ति। आमाम्। अस्माकं विद्यालये सङ्गोष्ठी, प्रतियोगितायोजनं, छात्रसभा, विद्वत्सङ्गोष्ठी, शास्त्र अभ्यासः, शास्त्रपाठः, अन्यविद्यालयस्य कार्यक्रमे गमनम् इत्येतत् सर्वम् अनुष्ठीयते। एवं भवत्या गुरुकुलं यत् प्रतिष्ठापितम् अत्र काश्यां तत्र काः शास्त्रशाखाः अध्याप्यन्ते, प्रगतिश्च कीदृशी अनुभूयते? अस्माकं विद्यालये वेदानां शुक्लयजुर्वेदमध्याह्निनी शाखा, सामवेदस्य कौतुम शाखा, पाणिनिव्याकरणं, न्यायदर्शनं, साहित्य इत्यादि अध्यापन्ते। एवं प्रगतिः अनुभूयते न वा? आं, प्रतिदिनं योगाभ्यासः अपि शिक्ष्यन्ते। तस्मात् मम इच्छा वर्तते अस्माकं छात्राः उत्तमपुरुषाः भवन्तु। महोदय, संस्कृतं प्रति भवत्याः नितराम् अनुरागः, किन्तु यदि जनाः कथयन्ति यत् या भाषा अतीव कठिना, यस्या व्याकरणं परुषं, यत्र भौतिकं विज्ञानं लुप्तप्रायं, यत्र न कश्चन वैज्ञानिक आविष्कारः, यत्र आधुनिकयन्त्रादिनिर्माणस्य काचित् चर्चापि नास्ति, सैवास्ति भवत्याः संस्कृतं, तर्हि एतद्विषये किमस्ति भवत्याः चिन्तनम्? मम दृष्टौ संस्कृते विज्ञानं भवति, एवम् आध्यात्मिकज्ञानमपि भवति। संस्कृतभाषा देवभाषा इति उच्यते। एवं सर्वे जीवनस्य लक्ष्यस्य कृते संस्कृतभाषा पठनीया। यतोहि जीवनलक्ष्यं पुरुषार्थं वर्तते, धर्म अर्थ काम मोक्ष। यदि मोक्षः मम लक्ष्यं वर्तते, तर्हि देवभाषा पठनीया। यतोहि भारतदेशे भारतात्तु प्रकाशने वर्तते, अतः यदि भारते निवसति तर्हि देवभाषा पठनीया एवम्। अत्यन्तं प्रासङ्गिकः आह्लादकरश्चाभूत् संवादः। वार्तावल्याः कृते अवसरं प्रदातुं भवत्यै वार्तावलीपक्षतः भूयो भूयः धन्यवादाः। नमो नमः। प्रणम्यते मया। संस्कृताध्ययन परंपरा मन्ये सर्वत्र परिवर्धमाना इव। आम्, अस्मदीया वार्तावली एतामेव परम्परां परिपोषयति। गवीश, तर्हि को विलम्बः वर्धामये व्यासप्रभागान्तर्गतं सरल संस्कृत शिक्षणक्रमं प्रति। नमस्कारः। अद्य पुनः संस्कृत शिक्षणक्रमे भवतीनां च हार्दं स्वागतं। पूर्वकक्षायां वयं सन्धिं पठितवन्तः। अद्य सन्धि अभ्यासम् एव करिष्यामः। यदा पूर्वपदान्ते विसर्गः भवति, उत्तरपदस्य आरम्भे तृतीयाक्षरः, चतुर्थाक्षरः, पञ्चमाक्षरः य र ल व ह इति वर्णाः भवन्ति, तदा विसर्गस्य कृते ओ भवति। यथा सिंहः गर्जति, तो भविष्यति सिंहो गर्जति। किं भविष्यति? सिंहो गर्जति। पूर्वपदान्ते विसर्गः, उत्तरपदस्य आरम्भे ग वर्तते, तृतीयाक्षरः वर्तते। एवमेव पूर्वपदस्य अन्ते विसर्गः, उत्तरपदस्य प्रारम्भे ध वर्तते, चतुर्थवर्णः वर्तते। गजः धावति, गजो धावति। एकः शब्दः भवति मनोरथः। किं भवति? मनोरथः। तो मनस् रथः। किं भवति? मनस् रथः। तो तर्हि विसर्गस्य कृते सकारः भवति, सकारस्य कृते रु भवति, तत्र रु भवति, तदा उ भवति, तदा मनो भवति। किं भवति? मनो। मनोवृत्ति। किं भवति? मनोवृत्ति। मनसः वृत्ति इति मनोवृत्ति। मनोविकारः। मनोव्यथा। व्यथा वर्तते मनसि,
तदा भवति मनोव्यथा। मनोव्यथा भवद्भिः श्रुतं तत्र भवति तपोवनं। तपोवनं श्रुतं न? तपोवनं तु तर्हि तपःशब्दः वर्तते। किं वर्तते? तमोहर। कः अस्ति तमोहर? सूर्यः। सूर्यः तमोहर, तमस्हर, तमस् अंधकारः। यः अंधकारं नाशयति सः तमोहरः। तत्र गुरुः अपि तमोहरः। तत्र गुरुः अपि तमोहरः। यदा विसर्गस्य पूर्वम् ई भवति तदा पदान्तस्य यः उत्तरपदं भवति तस्य प्रारम्भे कोऽपि स्वरः भवति तदा विसर्गस्य कृते र भवति। तदा विसर्गस्य कृते र भवति। तो भवान् अत्र आगच्छतु। एषः कविः। एषः कविः। एषः कविः। किन्तु यदा वयं वदिष्यामः कविरयं, कविः अयं, तदा संधि भविष्यति कविरयं। कविरयं किं? कविरयम्। एषा प्रीतिः। अत्र आगच्छतु, गच्छतु। एषा प्रीतिः, इयं प्रीतिः, इयं प्रीतिः। किन्तु यदा वयं वदिष्यामः प्रीति इयं, प्रीतिः इयं, तदा भविष्यति प्रीतिरियं। प्रीतिः प्रीतिरियं, प्रीतिरियं। गच्छतु। पूर्वपदान्ते अ आ इति वर्णो विहाय यदा अन्ये स्वरा भवन्ति उत्तरपदस्य आरम्भे केचन वर्णा भवन्ति, व्यञ्जना भवन्ति, व्यञ्जनवर्णा भवन्ति, तदा विसर्गस्य कृते र भवति। तदा विसर्गस्य कृते र भवति। यथा प्रीतिः हसति, प्रीतिः हसति, तदा भविष्यति प्रीतिर्हसति। किं भविष्यति? प्रीतिर्हसति। साम्प्रतम् एकं गीतं। संस्कृतेऽस्ति सद्ज्ञानं, संस्कृतेऽस्ति विज्ञानं, संस्कृतेऽस्ति चैतन्यं, संस्कृतेऽस्ति निर्माणं, वाङ्मयं च वेदानां, दर्शनं च वेदाङ्गं, जीवनस्य तात्पर्यं, तात्विकं च सत्काव्यं, मानवाय सद्वृत्तं, सौहृदं च कल्याणं, संस्कृतेऽस्ति सच्छास्त्रं, संस्कृतेऽस्ति संगीतं, संस्कृतेऽस्ति सद्ज्ञानं, संस्कृतेऽस्ति विज्ञानं। सम्पन्ना इयं कक्षा। आगामी सप्ताहे पुनः मिलिष्यामः। तावत्पर्यन्तं नमस्कारः। संधि पाठस्तु पठितः। सम्प्रति समागता गमनवेला। कथं गमनम्? इदानीमेव तु आगताः। कथं विस्मरति? अभी न जाओ छोड़कर इति स्पर्धागीतम्। अथ अद्य तु स्पर्धा विजेतुर्नामपि सूचनीयम्। रेखे, मया तु व्यासप्रभागात् परं परिधिप्रभागागमनवेला सङ्केतितासीत्। अथ च साहिर लुधियानवी विरचितं स्पर्धागीतमस्माकं को नु विस्मरेत्। एतस्य मनोमोहकस्य स्पर्धागीतस्य विशुद्ध मौलिकानुवाद प्रेषकेषु अन्यतमः झारखण्डीयः विन्ध्याचलपाण्डेयवर्यः साधुवादैः वर्धाप्यते। महोदयाय मदीयाः अपि शुभकामनाः। विहायमैवं ध्यायितुं न चेतः पूर्णतां गतम्। विहायमैवं ध्यायितुं न चेतः पूर्णतां गतम्। एषैव तु समागता, एषैव तु हि, एषैव तु समागता, वसन्ते नैव आवृता, समीरो गन्धिलः भवेत्, दृशं च मे विमोहयेत्, सायम् इदं गतं भवेत्।
सायम् इदं गतं भवेत् मनः सचेतनं भवेत् क्षणं जीवेयम् अहं पिबेयमल्पमासवं पिबेयमल्पमासवं मया न किञ्च भाषितं न किञ्च तु मया श्रुतं विहायमैवं ज्ञानितुं न चेतः पूर्णतां गतम् रेखे किं तावत् नूतनस्पर्धागीतं? गवीश, अस्माकं नूतनस्पर्धागीतम् अस्ति भावमयं, यत्र जीवनयात्रायै जिजीविषुः पथिकः अन्यान् अपि प्रेरयन्निव प्रतिभाति। गुलजार लिखितं किशोरकुमारेण च गीतं सुमधुरं गीतमिदम्। मुसाफिर हूँ यारो, न घर है न ठिकाना, मुझे चलते जाना है, बस चलते जाना। दर्शकाः, अस्य प्रेरकस्य गीतस्यानुवादः भवद्भिः करणीयः। प्रेरणीयानि स्वीयानि संस्कृतरागिमित्राण्यपि। एतस्यानुवादप्रेषणाय वर्तते अवधिः अद्य प्रभृति एप्रिल् मासस्य 24 दिनाङ्कः। स्पर्धापरिणामोद्घोषणा च तदनु 29 दिनाङ्के विधास्यते। रेखे, वार्तावली वैभवम् अनुदिनं वर्धते। तस्य प्रमाणमिदं यदस्माकं पार्श्वे समग्रभारतात् प्रतिक्रियाः आयान्ति। परं दुःखमिदं यत् समयाभावात् वयं सर्वान् एव सन्देशान् वक्तुं न पारयामः। भवतु, अद्यतनकार्यक्रमाय चितेषु सन्देशेषु तावत् नवदिल्लीतः श्रीयांशः वार्तावली दलवर्धापनपूर्वकं बालकेन्द्रितां पञ्चतन्त्रीयकथा प्रस्तुतिं प्रशंसन् इतोपि रम्यतरां सम्प्रस्तुतिम् अभिलषते। नूनं महोदय, वार्तावलीम् इतोपि रम्यतरां विधातुं भवादृशानां दर्शकानां प्रतिक्रियाः एव भवन्ति अस्मत्प्रेरकाः। एवमेव स्वप्रतिक्रियाः प्रेषयित्वा अस्माकम् उत्साहं वर्धयन्तु, मार्गदर्शनं च वार्तावल्याः कुर्वन्तु भवन्तः भवत्यश्च। दर्शकाः, साम्प्रतं तु विरमामः। तावत् सन्तिष्ठन्तां सर्वेऽपि प्रसन्नाननाः। आम्, बैसाखी पर्वोत्साहे निमग्नाः प्रसन्नान्विताश्च सन्तः भवन्तः आस्वादयन्तु पञ्जाबराज्यीयं लोकनृत्यानुगुणं सङ्गीतमिदं। भवेत् तावत् शुभं मङ्गलम्। कलुषम कलियामि मुधा चिंतावलिते जटतनया
डलिते